Sadhguru will now conduct the Panchabhuta Kriya. It invokes a certain aspect of Shiva known as Bhuteshwara, or the master of the elements. The Panchabhuta Kriya is a process of purifying the five elements within the human system known as Bhuta Shuddhi in the yogic system. The basis of all creation, including the physical body, are the five elements. The purification of these elements, earth, water, fire, air and space, stabilizes the body and mind and is particularly beneficial for those suffering from physical ailments, a weak constitution, psychological instabilities, disturbed sleep, and constant sense of fear. Through the Kriya, the qualities of each of these five elements are made accessible through a powerful process involving mantra, sound, yantra, form, tantra, technology, and sarvanga, sadhana, using the human body as an instrument of worship. The material form of each element, along with its corresponding mantra, and an elaborate series of movements are designed to create a certain reverberation, thus harmonizing this element within the human system. The Panchabhuta Kriya happens every month, and now we have an opportunity to participate online in this powerful Kriya.
देश प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यं सर्वं मानवाः दृढ़ा चिद्या वनस्पतीन् क्षमया ददश्योजसाः यते आप्रस्य विद्युतो दिवो वर्षन्ति वष्टयः सूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यं सर्वं मानवाः दृढ़ा चिद्या वनस्पति क्षमया ददश्योजसाः यत्ते आप्रस्य विद्युतो प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यं सर्वमानवाः दृढ़ा चिद्या वनस्पति क्षमया ददश्योजसाः यते आप्रस्य विद्युतो शन्ति वष्टयः एतद्देश प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यं सर्वं मानवाः दृढ़ा चिद्या वनस्पतीन् क्षमया ददश्योजसाः ते आप्रस्य विद्युतो दिवो वर्षन्ति वष्टयः एतद्देश प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यं सर्वमानवाः दृढ़ा चिद्या क्षमया ददश्योजसाः यत्ते आप्रस्य विद्युतो दिवो वर्षन्ति वर्षयः अन्नात् भवन्ति भूतानि पर्जन्यदन्न संभवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अद्यान्वचारिषं रसेना समगस्महि वयस्वानग्नागहि तमासा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यदन्न संभवः भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यदन्न संभवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः आहो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यदन्न संभवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः आहो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा।
अग्निधूतमृणीमहे होतरं विश्ववेधसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निहवीमभिः सदा हवन्त विश्वतिं हव्यवाहं पुरप्रियम् अग्निधूतमृणीमहे होतरं विश्ववेधसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निहवीमभिः सदा हवन्त विश्वतिं अव्यवाहं पुरप्रियम् अग्निधूतं प्रणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निहवीमभिः सदा हवन्त विश्वतिं अव्यवाहं पुरप्रियम् अग्निधूतं प्रणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निहवीमभिः सदा हवन्त विश्वतिं हव्यवाहं पुरप्रियम् अग्निधूतं ऋणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निहवीमभिः सदा हवन्त विश्वतिं हव्यवाहं अग्निमग्निहवीमभिः सदा हवन्त विश्वतिं हव्यवाहं पुरप्रियम् समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमः वायो शुक्रो अयामिते मध्वो अग्रं विवेष्टिषु आयाहि सोमपि वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमः वायो शुक्रो अयामिते मध्वो अग्रं दिवेष्टिषु आयाहि सोमपीतये स्पार्हो समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमः वायो शुक्रो अयामिते मध्वो अग्रं दिवेष्टिषु आयाहि सोमपीतये स्पार्हो समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमः वायो शुक्रो अयामिते मध्वो अग्रं दिवेष्टिषु आयाहि सोमपीतये स्पार्हो
विवृतं विभ्रुतो ये हविंषि ये श्रोत्या विभ्रुतो ये मनुष्या द्यावात् पृथ्वी भवतं ये श्रोणे द्यावात् पृथ्वी भवतं ये श्रोणे तेनो मुञ्चत मां वासः नमस्तुत्याद्यावत् पृथिव्यामन्तरिक्ष्याम्योद्याव नमस्तुत्याद्यावत् पृथिव्यामन्तरिक्ष्याम्योद्याव हविंषि शूरीश्वर हविंषि शूरीश्वर भूमिमङ्गलम् उदगमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् जगतमङ्गलम् देहमङ्गलम् देहमङ्गलम् मनोमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् आत्ममङ्गलम् भूमिमङ्गलम् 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 उदगमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् जगतमङ्गलम् देहमङ्गलम् देहमङ्गलम् मनोमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् आत्ममङ्गलम् भूमिमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् देहमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 मनोबुद्ध्यहङ्कारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमेर्न तेजो न वायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर्न वा पञ्चकोश न वा पाणिपादं न चोपस्तपायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहौ न मे वै मदो नैव मात्सर्यभावः न धर्मो न च
जातो न कामो न मोक्षः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न दीतं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे मृत्युशङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्मः न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं अहं निर्विकल्पो निराकाररूपो विबुध्वा च सर्वत्र सर्वेन्द्रियाणां न च सङ्गतं नैव मुक्तेर्न मे यः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं मनोबुद्ध्यहङ्कारचित्तानिनाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योम भूमे न तेजो न वायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्च वायु न वा सप्तधातु न वा पञ्चकोश न वा पाणिपादं न चोपस्तपायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहौ न मे वै मदो नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे मृत्युशङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्मः न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं अहं निर्विकल्पो निराकाररूपो विबुध्वा च सर्वत्र सर्वेन्द्रियाणां न च सङ्गतं नैव मुक्तेर्न मे यः चिदानन्दरूपा शिवोऽहं शिवोऽहं